ब्रह्मविष्णुरुद्रकृतं सूर्यस्तोत्रम् ब्रह्मविष्णुरुद्राऊचुः आदिदेवोऽसि देवानामीश्वराणां त्वमीश्वरः आदिकर्तासि भूतानां देवदेव सनातन जीवनं सर्वसत्त्वानां देवगन्धर्वरक्षसां मुनिकिन्नरसिद्धानां तथैवोरगपक्षिणां त्वं ब्रह्मा त्वं महादेवस्त्वं विष्णुस्त्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च विवस्वान्वरुणस्तथा त्वं कालः सृष्टिकर्ता च हर्ता त्राता प्रभुस्तथा सरितः सागराः शैला विद्युदिन्द्रधनूंसि च प्रलयः प्रभवश्चैव व्यक्ताव्यक्तसनातनः ईश्वरात् परतो विद्या विद्यायाः परतः शिवः शिवात् परतरो देवस्त्वमेव परमेश्वरः सर्वतः पाणिपादस्त्वं सर्वतोऽक्षिशिरोमुखः सहस्रांशुस्त्वं तु देव सहस्रकिरणस्तथा भूरादिभूर्भुवः स्वश्च महर्जनस्तपस्तथा प्रदीप्तं दीप्तिमन्नित्यं सर्वलोकप्रकाशकं दुर्निरीक्ष्यं सुरेन्द्राणां यद्रूपं तस्य ते नमः सुरसिद्धगणैर्जुष्टं भृग्वत्त्रिपुलहादिभिः शुभं परममव्यग्रं यद्रूपं तस्य ते नमः पञ्चातीतस्थितं तद्वै दशैकादश एव च अर्धमासमतिक्रम्य स्थितं तत्सूर्यमण्डले तस्मै रूपाय ते देव प्रणताः सर्वदेवताः विश्वकृद्विश्वभूतं च विश्वानरसुरार्चितं विश्वस्थितमचिन्त्यं च यद्रूपं तस्य ते नमः परं यज्ञात् परं देवात् परं लोकात् परं दिवः दुरतिक्रमेति यः ख्यातस्तस्मादपि परं परात् परमात्मेति विख्यातं यद्रूपं तस्य ते नमः अविज्ञेयमच्चित्यं च अध्यात्मगतमव्ययम् अनादिनिधनं देवं यद्रूपं तस्य ते नमः नमो नमः कारणकारणाय नमो नमः पापविनाशनाय नमो नमो वन्दितवन्दनाय नमो नमो रोगविनाशनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वबलप्रदाय नमो नमो ज्ञाननिधे सदैव नमो नमः पञ्चदशात्मकाय नमो नमः पञ्चदशात्मकाय ब्रह्मविष्णुरुद्रादिकृतं सूर्यस्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। व्यासप्रोक्तं सूर्यहृदयस्तोत्रम् व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैर्यजुषामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः
प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यमुमायाः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमम्। प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय दुजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितम्। सर्वपापप्रशमनं वेदसारसमुद्भवम्। ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम्। ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम्। श्रीसूर्याष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। आचम्य संकल्पः। श्रीसूर्यनारायणदेवतामुद्दिश्य प्रीत्यर्थं श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रपठनं करिष्ये। विनियोगः। अस्य श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्रीसूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं। श्रीसूर्यनारायणदेवता प्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रां अघोर श्रीसूर्यनारायणाय अङ्गुष्ठाभ्यां नमः। हृदयाय नमः। ॐ ह्रीं चतुर्वेदपरायणाय तर्जनीभ्यां नमः। शिरसे स्वाहा। ॐ ह्रूं उग्रभयङ्कराय मध्यमाभ्यां नमः। शिखायै वषट्। ॐ ह्रैं श्रीसूर्यनारायणाय अनामिकाभ्यां नमः। कवचाय हुम्। ॐ हौं कौपीनमौञ्जीयधराय कनिष्ठिकाभ्यां नमः। नेतत्रयाय वौषट्। ॐ ह्रं सहस्रकिरणाय करतलकरपृष्ठाभ्यां नमः। स्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम्। सुरगणपितृयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करम्। लमिति पञ्चपूजां कृत्वा गुरुध्यानं कुर्यात्। सूर्यो अर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः।
क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्यो अर्यमा भगत्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दौ वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वर्धः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धनवन्तरिर्धूमकेतुरादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राश्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्तवान् सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं तमपि मनस्य विधेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुच्यते शोकदावाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान् स्वर्भुवर्भूरोमिति दिग्विमोकः हरिः ओं तत्सत् श्रीसूर्यनारायणपरब्रह्मार्पणमस्तु। श्रीमहाभारते युधिष्ठिरधौम्यसंवादे सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ब्रह्मविष्णुरुद्रकृतं सूर्यस्तोत्रम्। ब्रह्मविष्णुरुद्राऊचुः आदिदेवोऽसि देवानामीश्वराणां त्वमीश्वरः आदिकर्तासि भूतानां देवदेव सनातन जीवनं सर्वसत्त्वानां देवगन्धर्वरक्षसां मुनिकिन्नरसिद्धानां तथैवोरगपक्षिणां त्वं ब्रह्मा त्वं महादेवस्त्वं विष्णुस्त्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च विवस्वान् वरुणस्तथा त्वं कालः सृष्टिकर्ता च हर्ता त्राता प्रभुस्तथा सरितः सागराः शैला विद्युदिन्द्रधनूंसि च प्रलयः प्रभवश्चैव व्यक्ताव्यक्तसनातनः ईश्वरात् परतो विद्या विद्यायाः परतः शिवः
शिवात् परतरो देवस्त्वमेव परमेश्वरः। सर्वतः पाणिपादस्त्वं सर्वतोऽक्षिशिरोमुखः। सहस्रांशुस्त्वं तु देव सहस्रकिरणस्तथा। भूरादिभूर्भुवः स्वश्च महर्जनस्तपस्तथा। प्रदीप्तं दीप्तिमन्नित्यं सर्वलोकप्रकाशकं। दुर्निरीक्ष्यं सुरेन्द्राणां यद्रूपं तस्य ते नमः। सुरसिद्धगणैर्जुष्टं भृग्वत्त्रिपुलहादिभिः। शुभं परममव्यग्रं यद्रूपं तस्य ते नमः। पञ्चातीतस्थितं तद्वै दशैकादश एव च। अर्धमासमतिक्रम्य स्थितं तत्सूर्यमण्डले। तस्मै रूपाय ते देव प्रणताः सर्वदेवताः। विश्वकृद्विश्वभूतं च विश्वानरसुरार्चितं। विश्वस्थितमचिन्त्यं च यद्रूपं तस्य ते नमः। परं यज्ञात् परं देवात् परं लोकात् परं दिवः। दुरतिक्रमेति यः ख्यातस्तस्मादपि परं परात्। परमात्मेति विख्यातं यद्रूपं तस्य ते नमः। अविज्ञेयमच्चित्यं च अध्यात्मगतमव्ययम्। अनादिनिधनं देवं यद्रूपं तस्य ते नमः। नमो नमः कारणकारणाय। नमो नमः पापविनाशनाय। नमो नमो वन्दितवन्दनाय। नमो नमो रोगविनाशनाय। नमो नमः सर्ववरप्रदाय। नमो नमः सर्वबलप्रदाय। नमो नमो ज्ञाननिधे सदैव। नमो नमः पञ्चदशात्मकाय। नमो नमः पञ्चदशात्मकाय। ब्रह्मविष्णुरुद्रादिकृतं सूर्यस्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। व्यास प्रोक्तं सूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरैर्यजुषामसम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं। कुर्वीत प्रणतिं भूमौ मूर्धना तेनैव मन्त्रतः। ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे। निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यमुमायाः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं।
नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम् ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम्। श्रीसूर्याष्टोत्तरशतनामस्तोत्रं श्रीगणेशाय नमः। आचम्य संकल्पः श्रीसूर्यनारायणदेवतामुद्दिश्य प्रीत्यर्थं श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रपठनं करिष्ये। विनियोगः अस्य श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं श्रीसूर्यनारायणदेवता प्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रां अघोर श्रीसूर्यनारायणाय अंगुष्ठाभ्यां नमः। हृदयाय नमः। ॐ ह्रीं चतुर्वेदपरायणाय तर्जनीभ्यां नमः। शिरसे स्वाहा। ॐ ह्रूं उग्रभयङ्कराय मध्यमाभ्यां नमः। शिखायै वषट्। ॐ ह्रैं श्रीसूर्यनारायणाय अनामिकाभ्यां नमः। कवचाय हुम्। ॐ हौं कौपीनमौञ्जीयधराय कनिष्ठिकाभ्यां नमः। नेतत्रयाय वौषट्। ॐ ह्रं सहस्रकिरणाय करतलकरपृष्ठाभ्यां नमः। स्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम् सुरगणपितृयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करम्। लमिति पञ्चपूजां कृत्वा गुरुध्यानं कुर्यात्। सूर्यो अर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः। क्षणं चाकुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम्। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्यो अर्यमा भगत्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दौ वैश्रवणो यमः। वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा।
संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वर्धः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धनवन्तरिर्धूमकेतुरादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राश्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्तवान् सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं तमपि मनस्य विधेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुच्यते शोकदावाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान् स्वर्भुवर्भूरोमिति दिग्विमोकः हरिः ओं तत्सत् श्रीसूर्यनारायणपरब्रह्मार्पणमस्तु। श्रीमहाभारते युधिष्ठिरधौम्यसंवादे सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ब्रह्मविष्णुरुद्रकृतं सूर्यस्तोत्रम्। ब्रह्मविष्णुरुद्राऊचुः आदिदेवोऽसि देवानामीश्वराणां त्वमीश्वरः आदिकर्तासि भूतानां देवदेव सनातन जीवनं सर्वसत्त्वानां देवगन्धर्वरक्षसां मुनिकिन्नरसिद्धानां तथैवोरगपक्षिणां त्वं ब्रह्मा त्वं महादेवस्त्वं विष्णुस्त्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च विवस्वान्वरुणस्तथा त्वं कालः सृष्टिकर्ता च हर्ता त्राता प्रभुस्तथा सरितः सागराः शैला विद्युदिन्द्रधनूंसि च प्रलयः प्रभवश्चैव व्यक्ताव्यक्तसनातनः ईश्वरात् परतो विद्या विद्यायाः परतः शिवः शिवात् परतरो देवस्त्वमेव परमेश्वरः सर्वतः पाणिपादस्त्वं सर्वतोऽक्षिशिरोमुखः सहस्रांशुस्त्वं तु देव सहस्रकिरणस्तथा भूरादिभूर्भुवः स्वश्च महर्जनस्तपस्तथा प्रदीप्तं दीप्तिमन्नित्यं सर्वलोकप्रकाशकं दुर्निरीक्ष्यं सुरेन्द्राणां यद्रूपं तस्य ते नमः सुरसिद्धगणैर्जुष्टं भृग्वत्रिपुलहादिभिः शुभं परममव्यग्रं यद्रूपं तस्य ते नमः पञ्चातीतस्थितं तद्वै दशैकादश एव च अर्धमासमतिक्रम्य स्थितं तत्सूर्यमण्डले तस्मै रूपाय ते देव प्रणताः सर्वदेवताः विश्वकृद्विश्वभूतं च विश्वानरसुरार्चितं विश्वस्थितमचिन्त्यं च यद्रूपं तस्य ते नमः
परं यज्ञात् परं देवात् परं लोकात् परं दिवः दुरतिक्रमेति यः ख्यातस्तस्मादपि परं परात् परमात्मेति विख्यातं यद्रूपं तस्य ते नमः अविज्ञेयमच्चित्यं च अध्यात्मगतमव्ययम् अनादिनिधनं देवं यद्रूपं तस्य ते नमः नमो नमः कारणकारणाय नमो नमः पापविनाशनाय नमो नमो वन्दितवन्दनाय नमो नमो रोगविनाशनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वबलप्रदाय नमो नमो ज्ञाननिधे सदैव नमो नमः पञ्चदशात्मकाय नमो नमः पञ्चदशात्मकाय ब्रह्मविष्णुरुद्रादिकृतं सूर्यस्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। व्यास प्रोक्तं सूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैर्यजुषामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यमुमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमम् प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा
शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम्। श्रीसूर्याष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। आचम्य संकल्पः। श्रीसूर्यनारायणदेवतामुद्दिश्य प्रीत्यर्थं श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रपठनं करिष्ये। विनियोगः। अस्य श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्रीसूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकम्। श्रीसूर्यनारायणदेवता प्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रां अघोर श्रीसूर्यनारायणाय अङ्गुष्ठाभ्यां नमः। हृदयाय नमः। ॐ ह्रीं चतुर्वेदपरायणाय तर्जनीभ्यां नमः। शिरसे स्वाहा। ॐ ह्रूं उग्रभयङ्कराय मध्यमाभ्यां नमः। शिखायै वषट्। ॐ ह्रैं श्रीसूर्यनारायणाय अनामिकाभ्यां नमः। कवचाय हुम्। ॐ हौं कौपीनमौञ्जीयधराय कनिष्ठिकाभ्यां नमः। नेतत्रयाय वौषट्। ॐ ह्रं सहस्रकिरणाय करतलकरपृष्ठाभ्यां नमः। स्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम्। सुरगणपितृयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करम्। लमिति पञ्चपूजां कृत्वा गुरुध्यानं कुर्यात्। सूर्यो अर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः। क्षणं चाकुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम्। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने। नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्यो अर्यमा भगत्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दौ वैश्रवणो यमः। वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिह। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वर्धः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुरादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः।
चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना। शक्राश्च नारदः प्राप्तो धौम्यश्च तदनन्तरम्। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं तमपि मनस्य विधेहि भास्करं। सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः। विमुच्यते शोकदावाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान्। स्वर्भुवर्भूरोमिति दिग्विमोकः। हरिः ओं तत्सत्। श्रीसूर्यनारायण परब्रह्मार्पणमस्तु। श्रीमहाभारते युधिष्ठिरधौम्यसंवादे सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ब्रह्मविष्णुरुद्रकृतं सूर्यस्तोत्रम्। ब्रह्मविष्णुरुद्राऊचुः आदिदेवोऽसि देवानामीश्वराणां त्वमीश्वरः। आदिकर्तासि भूतानां देवदेव सनातन। जीवनं सर्वसत्त्वानां देवगन्धर्वरक्षसां मुनिकिन्नरसिद्धानां तथैवोरगपक्षिणां। त्वं ब्रह्मा त्वं महादेवस्त्वं विष्णुस्त्वं प्रजापतिः। वायुरिन्द्रश्च सोमश्च विवस्वान्वरुणस्तथा। त्वं कालः सृष्टिकर्ता च हर्ता त्राता प्रभुस्तथा। सरितः सागराः शैला विद्युदिन्द्रधनूंसि च। प्रलयः प्रभवश्चैव व्यक्ताव्यक्तसनातनः। ईश्वरात् परतो विद्या विद्यायाः परतः शिवः। शिवात् परतरो देवस्त्वमेव परमेश्वरः। सर्वतः पाणिपादस्त्वं सर्वतोऽक्षिशिरोमुखः। सहस्रांशुस्त्वं तु देव सहस्रकिरणस्तथा। भूरादिभूर्भुवः स्वश्च महर्जनस्तपस्तथा। प्रदीप्तं दीप्तिमन्नित्यं सर्वलोकप्रकाशकं। दुर्निरीक्ष्यं सुरेन्द्राणां यद्रूपं तस्य ते नमः। सुरसिद्धगणैर्जुष्टं भृग्वत्रिपुलहादिभिः। शुभं परममव्यग्रं यद्रूपं तस्य ते नमः। पञ्चातीतस्थितं तद्वै दशैकादश एव च। अर्धमासमतिक्रम्य स्थितं तत्सूर्यमण्डले। तस्मै रूपाय ते देव प्रणताः सर्वदेवताः। विश्वकृद्विश्वभूतं च विश्वानरसुरार्चितं। विश्वस्थितमचिन्त्यं च यद्रूपं तस्य ते नमः। परं यज्ञात् परं देवात् परं लोकात् परं दिवः। दुरतिक्रमेति यः ख्यातस्तस्मादपि परं परात्। परमात्मेति विख्यातं यद्रूपं तस्य ते नमः। अविज्ञेयमच्चित्यं च अध्यात्मगतमव्ययम्। अनादिनिधनं देवं यद्रूपं तस्य ते नमः। नमो नमः कारणकारणाय। नमो नमः पापविनाशनाय। नमो नमो वन्दितवन्दनाय। नमो नमो रोगविनाशनाय। नमो नमः सर्ववरप्रदाय। नमो नमः सर्वबलप्रदाय। नमो नमो ज्ञाननिधे सदैव। नमो नमः पञ्चदशात्मकाय।
नमो नमः पञ्चदशात्मकाय ब्रह्मविष्णुरुद्रादिकृतं सूर्यस्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। व्यास प्रोक्तं सूर्यहृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैर्यजुषामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः। ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यमुमायाः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरम्। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिम्। विश्वं पशुपतिं भीमं नरनारीशरीरिणम्। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमम्। प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय दुजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवम्। ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम्। ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम्। श्रीसूर्याष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। आचम्य संकल्पः। श्रीसूर्यनारायणदेवतामुद्दिश्य प्रीत्यर्थं श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रपठनं करिष्ये। विनियोगः। अस्य श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्रीसूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं
श्रीसूर्यनारायणदेवताप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रां अघोर श्रीसूर्यनारायणाय अङ्गुष्ठाभ्यां नमः, हृदयाय नमः। ॐ ह्रीं चतुर्वेदपरायणाय तर्जनीभ्यां नमः, शिरसे स्वाहा। ॐ ह्रूं उग्रभयङ्कराय मध्यमाभ्यां नमः, शिखायै वषट्। ॐ ह्रैं श्रीसूर्यनारायणाय अनामिकाभ्यां नमः, कवचाय हुं। ॐ हौं कौपीनमौञ्जीयधराय कनिष्ठिकाभ्यां नमः, नेतत्रयाय वौषट्। ॐ ह्रं सहस्रकिरणाय करतलकरपृष्ठाभ्यां नमः, स्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम्। सुरगणपितृयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करम्। लमिति पञ्चपूजां कृत्वा गुरुध्यानं कुर्यात्। सूर्यो अर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः। क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने। नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्यो अर्यमा भगत्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दौ वैश्रवणो यमः। वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिह। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वर्धः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धनवन्तरिर्धूमकेतुरादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना। शक्राश्च नारदः प्राप्तो धौम्यश्च तदनन्तरम्। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं। वरकनकहुतासनप्रभं तमपि मनस्य विधेहि भास्करं। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः। स्मृतिं च मेधां च स विन्दते पराम्। इमं स्तवं देववरस्य यो नरः। प्रकीर्तयेच्छुचिसुमनाः समाहितः।
विमुच्यते शोकदावाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान् स्वर्भुवर्भूरोमिति दिग्विमोकः। हरिः ओं तत्सत्। श्रीसूर्यनारायण परब्रह्मार्पणमस्तु। श्रीमहाभारते युधिष्ठिरधौम्य संवादे सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ब्रह्मविष्णुरुद्रकृतं सूर्यस्तोत्रम्। ब्रह्मविष्णुरुद्राऊचुः आदिदेवोऽसि देवानामीश्वराणां त्वमीश्वरः। आदिकर्तासि भूतानां देवदेव सनातन। जीवनं सर्वसत्त्वानां देवगन्धर्वरक्षसां मुनिकिन्नरसिद्धानां तथैवोरगपक्षिणां। त्वं ब्रह्मा त्वं महादेवस्त्वं विष्णुस्त्वं प्रजापतिः। वायुरिन्द्रश्च सोमश्च विवस्वान्वरुणस्तथा। त्वं कालः सृष्टिकर्ता च हर्ता त्राता प्रभुस्तथा। सरितः सागराः शैला विद्युदिन्द्रधनूंसि च। प्रलयः प्रभवश्चैव व्यक्ताव्यक्तसनातनः। ईश्वरात् परतो विद्या विद्यायाः परतः शिवः। शिवात् परतरो देवस्त्वमेव परमेश्वरः। सर्वतः पाणिपादस्त्वं सर्वतोऽक्षिशिरोमुखः। सहस्रांशुस्त्वं तु देव सहस्रकिरणस्तथा। भूरादिभूर्भुवः स्वश्च महर्जनस्तपस्तथा। प्रदीप्तं दीप्तिमन्नित्यं सर्वलोकप्रकाशकं। दुर्निरीक्ष्यं सुरेन्द्राणां यद्रूपं तस्य ते नमः। सुरसिद्धगणैर्जुष्टं भृग्वत्रिपुलहादिभिः। शुभं परममव्यग्रं यद्रूपं तस्य ते नमः। पञ्चातीतस्थितं तद्वै दशैकादश एव च। अर्धमासमतिक्रम्य स्थितं तत्सूर्यमण्डले। तस्मै रूपाय ते देव प्रणताः सर्वदेवताः। विश्वकृद्विश्वभूतं च विश्वानरसुरार्चितं। विश्वस्थितमचिन्त्यं च यद्रूपं तस्य ते नमः। परं यज्ञात् परं देवात् परं लोकात् परं दिवः। दुरतिक्रमेति यः ख्यातस्तस्मादपि परं परात्। परमात्मेति विख्यातं यद्रूपं तस्य ते नमः। अविज्ञेयमच्चित्यं च अध्यात्मगतमव्ययम्। अनादिनिधनं देवं यद्रूपं तस्य ते नमः। नमो नमः कारणकारणाय। नमो नमः पापविनाशनाय। नमो नमो वन्दितवन्दनाय। नमो नमो रोगविनाशनाय। नमो नमः सर्ववरप्रदाय। नमो नमः सर्वबलप्रदाय। नमो नमो ज्ञाननिधे सदैव। नमो नमः पञ्चदशात्मकाय। नमो नमः पञ्चदशात्मकाय। ब्रह्मविष्णुरुद्रादिकृतं सूर्यस्तोत्रं सम्पूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। व्यासप्रोक्तं सूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरैर्यजुषामसम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं। कुर्वीत प्रणतिं भूमौ मूर्धना तेनैव मन्त्रतः। ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे। निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे।
नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनम्। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यमुमायाः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरम्। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिम्। विश्वं पशुपतिं भीमं नरनारीशरीरिणम्। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमम्। प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय दुजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितम्। सर्वपापप्रशमनं वेदसारसमुद्भवम्। ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम्। ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम्। श्रीसूर्याष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। आचम्य संकल्पः। श्रीसूर्यनारायणदेवतामुद्दिश्य प्रीत्यर्थं श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रपठनं करिष्ये। विनियोगः। अस्य श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्रीसूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं। श्रीसूर्यनारायणदेवता प्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रां अघोर श्रीसूर्यनारायणाय अङ्गुष्ठाभ्यां नमः। हृदयाय नमः। ॐ ह्रीं चतुर्वेदपरायणाय तर्जनीभ्यां नमः। शिरसे स्वाहा। ॐ ह्रूं उग्रभयङ्कराय मध्यमाभ्यां नमः। शिखायै वषट्। ॐ ह्रैं श्रीसूर्यनारायणाय अनामिकाभ्यां नमः। कवचाय हुम्। ॐ हौं कौपीनमौञ्जीयधराय कनिष्ठिकाभ्यां नमः। नेतत्रयाय वौषट्। ॐ ह्रं सहस्रकिरणाय करतलकरपृष्ठाभ्यां नमः। स्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम्। सुरगणपितृयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं
प्रणिपतितोऽस्मि हिताय भास्करम् लमिति पञ्चपूजां कृत्वा गुरुध्यानं कुर्यात्। सूर्यो अर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्यो अर्यमा भगत्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दौ वैश्रवणो यमः। वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिह। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वर्धः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुरादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना। शक्राश्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं। वरकनकहुतासनप्रभं तमपि मनस्य विधेहि भास्करं। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः। विमुच्यते शोकदावाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान्। स्वर्भुवर्भूरोमिति दिग्विमोकः। हरिः ओं तत्सत्। श्रीसूर्यनारायण परब्रह्मार्पणमस्तु। श्रीमहाभारते युधिष्ठिरधौम्यसंवादे सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ब्रह्मविष्णुरुद्रकृतं सूर्यस्तोत्रम्। ब्रह्मविष्णुरुद्राऊचुः आदिदेवोऽसि देवानामीश्वराणां त्वमीश्वरः। आदिकर्तासि भूतानां देवदेव सनातन। जीवनं सर्वसत्त्वानां देवगन्धर्वरक्षसां। मुनिकिन्नरसिद्धानां तथैवोरगपक्षिणां। त्वं ब्रह्मा त्वं महादेवस्त्वं विष्णुस्त्वं प्रजापतिः।
वायुरिन्द्रश्च सोमश्च विवस्वान्वरुणस्तथा त्वं कालः सृष्टिकर्ता च हर्ता त्राता प्रभुस्तथा सरितः सागराः शैला विद्युदिन्द्रधनूंसि च प्रलयः प्रभवश्चैव व्यक्ताव्यक्तसनातनः ईश्वरात् परतो विद्या विद्यायाः परतः शिवः शिवात् परतरो देवस्त्वमेव परमेश्वरः सर्वतः पाणिपादस्त्वं सर्वतोऽक्षिशिरोमुखः सहस्रांशुस्त्वं तु देव सहस्रकिरणस्तथा भूरादिभूर्भुवः स्वश्च महर्जनस्तपस्तथा प्रदीप्तं दीप्तिमन्नित्यं सर्वलोकप्रकाशकं दुर्निरीक्ष्यं सुरेन्द्राणां यद्रूपं तस्य ते नमः सुरसिद्धगणैर्जुष्टं भृग्वत्त्रिपुलहादिभिः शुभं परममव्यग्रं यद्रूपं तस्य ते नमः पञ्चातीतस्थितं तद्वै दशैकादश एव च अर्धमासमतिक्रम्य स्थितं तत्सूर्यमण्डले तस्मै रूपाय ते देव प्रणताः सर्वदेवताः विश्वकृद्विश्वभूतं च विश्वानरसुरार्चितं विश्वस्थितमचिन्त्यं च यद्रूपं तस्य ते नमः परं यज्ञात् परं देवात् परं लोकात् परं दिवः दुरतिक्रमेति यः ख्यातस्तस्मादपि परं परात् परमात्मेति विख्यातं यद्रूपं तस्य ते नमः अविज्ञेयमच्चित्यं च अध्यात्मगतमव्ययम् अनादिनिधनं देवं यद्रूपं तस्य ते नमः नमो नमः कारणकारणाय नमो नमः पापविनाशनाय नमो नमो वन्दितवन्दनाय नमो नमो रोगविनाशनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वबलप्रदाय नमो नमो ज्ञाननिधे सदैव नमो नमः पञ्चदशात्मकाय नमो नमः पञ्चदशात्मकाय ब्रह्मविष्णुरुद्रादिकृतं सूर्यस्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। व्यास प्रोक्तं सूर्यहृदय स्तोत्रं व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैर्यजुषामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यमुमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते
नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमम्। प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय दुजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितम्। सर्वपापप्रशमनं वेदसारसमुद्भवम्। ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम्। ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम्। श्रीसूर्याष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। आचम्य संकल्पः। श्रीसूर्यनारायणदेवतामुद्दिश्य प्रीत्यर्थं श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रपठनं करिष्ये। विनियोगः। अस्य श्रीसूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्रीसूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकम्। श्रीसूर्यनारायणदेवता प्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रां अघोर श्रीसूर्यनारायणाय अङ्गुष्ठाभ्यां नमः। हृदयाय नमः। ॐ ह्रीं चतुर्वेदपरायणाय तर्जनीभ्यां नमः। शिरसे स्वाहा। ॐ ह्रूं उग्रभयङ्कराय मध्यमाभ्यां नमः। शिखायै वषट्। ॐ ह्रैं श्रीसूर्यनारायणाय अनामिकाभ्यां नमः। कवचाय हुम्। ॐ हौं कौपीनमौञ्जीयधराय कनिष्ठिकाभ्यां नमः। नेतत्रयाय वौषट्। ॐ ह्रं सहस्रकिरणाय करतलकरपृष्ठाभ्यां नमः। स्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम्। सुरगणपितृयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करम्। लमिति पञ्चपूजां कृत्वा गुरुध्यानं कुर्यात्। सूर्यो अर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः। क्षणं चाकुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम्। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने। नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्यो अर्यमा भगत्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः।
ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दौ वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंशुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वर्धः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धनवन्तरिर्धूमकेतुरादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राश्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्तवान् सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं तमपि मनस्य विधेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुच्यते शोकदावाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान् स्वर्भुवर्भूरोमिति दिग्विमोकः हरिः ओं तत्सत् श्रीसूर्यनारायणपरब्रह्मार्पणमस्तु। श्रीमहाभारते युधिष्ठिरधौम्यसंवादे सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।